वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। नमो नमः। अहं श्री सोमनाथ संस्कृत विश्वविद्यालयस्य शास्त्री शिक्षाशास्त्री तृतीयवर्षस्य छात्रा ईशा शुक्लः प्रणमामि। धन्यास्मि भारतत्वेन। कारणम् अस्माकं पवित्रभारतभूम्याः भाषा अस्ति संस्कृतम्। सरला भाषा, सरसा भाषा, सुरससुबोधा विश्वमनोज्ञा, नैवाक्लिष्टा न च कठिना संस्कृतभाषा अस्ति। अस्माकं भारतीयसंस्कृत्याः मूल आधारः षोडशसंस्काराः अपि संस्कृते एव सन्ति। 4 वेदाः, उपनिषदः, पुराणानि, महाभारतं, रामायणम् आदि सर्वमपि संस्कृते एव सन्ति। अतः एव धन्यास्मि संस्कृतत्वेन। अस्माकं भारतदेशस्य आदरणीयाः प्रधानमन्त्री श्री नरेन्द्रमोदी महोदयानां प्रेरणया एवं अस्माकं श्री सोमनाथ संस्कृत विश्वविद्यालयस्य आदरणीयाः कुलपतिवर्याः श्री सुकान्तकुमार सेनापति महोदयानां मार्गदर्शनेन अस्माकं विश्वविद्यालये अपि श्रावणीपूर्णिमायाः पावन अवसरे संस्कृतदिनस्य समग्र संस्कृतसप्ताहस्य च भव्यं दिव्यं च आयोजनं भविष्यति। न केवलम् अस्माकं विश्वविद्यालये अपि तु समग्र भारतवर्षे संस्कृतदिनस्य संस्कृतसप्ताहस्य च आयोजनं भविष्यति एव। अतः अहं नम्रनिवेदनं करोमि यत् भवतां ग्रामे, नगरे, विद्यालये वा विश्वविद्यालये संस्कृतदिनस्य आयोजनं भवति, तत्र गत्वा संस्कृतमातुः सेवा श्रवणं च कृत्वा धन्याः भवामः। संस्कृतमातुः सेवा अस्माकं सर्वे भारतीयजनानां कर्तव्यमस्ति। अतः आगच्छन्तु, वयं मिलित्वा दृढसङ्कल्पः कुर्मः यत् संस्कृतस्य सेवनं संस्कृताय जीवनं लोकहितसमृद्धये भवतु तनुसमर्पणम् भवतु तनुसमर्पणम्। जयतु संस्कृतं, जयतु भारतम्।